क्लास। अस्तु। अद्यतन पाठः षष्ठः पाठः। विषयाः गीतं, सम्भाषणं, षष्ठी बहुवचनरूपाणां पुनरावर्तनं, क्रियापदानां बहुवचनं वर्तमाने, तदेव अस्माकम् अनुक्रमणिका अस्ति। आदौ गीतम्। एषः स्नेहालुः तातः। वदन्तु। एषः स्नेहालुः तातः। अङ्गुष्ठः। एषः स्नेहालुः। अस्य नाम अङ्गुष्ठः। अस्य नाम अङ्गुष्ठः। अङ्गुष्ठः एव पुल्लिङ्गपदं सर्वे अन्य सर्वे स्त्रीलिङ्गपदाः। अतः निकटे निवसति ननु माता। निकटे निवसति ननु माता। नाम तर्जनी तस्याः। नाम तर्जनी तस्याः। ज्येष्ठा पुत्री दीर्घतमा। ज्येष्ठा पुत्री दीर्घतमा। तस्या नाम मध्यमा। तस्या नाम मध्यमा। तस्या भगिनी मनोरमा। तस्या भगिनी मनोरमा। अस्ति ननु सा अनामिका। अस्ति ननु सा अनामिका। अन्ते भवति कनिष्ठबाला। अन्ते भवति कनिष्ठबाला। तस्या नाम कनिष्ठिका। तस्या नाम कनिष्ठिका। हस्तद्वयेन प्रणमामि। हस्तद्वयेन प्रणमामि। आशीर्वादं विन्दामि। आशीर्वादं विन्दामि। अस्तु। अत्र अङ्गुष्ठः पुल्लिङ्गपदं, तर्जनी अस्ति। येन वयं तर्जनं कुर्मः। एषः एषः इति सर्वदा तर्जयामः, अतः एव तस्य नाम तर्जनी इति। अनन्तरमस्ति मध्यमा। मध्ये अस्ति इति कारणात् मध्यमा दीर्घतमा भवति। यस्य नामः न एव न भवति, अतः अनामिका। नामिका। नाम नास्ति इति। सा मनोरमा इति अस्ति इति किमर्थम् इत्युक्ते तत्र एव एतत् रिङ्ग् स्थापयामः, मुद्रिकां स्थापयामः, अतः अनामिका मनोरमा इति। अन्ते भवति कनिष्ठबाल कनिष्ठिका। कनिष्ठं सर्वेषु कनिष्ठतमम् अस्ति, अतः कनिष्ठिका इति तस्य नाम। अस्तु। विन्दामि इत्युक्ते प्राप्नोमि। प्राप्नोमि। अस्तु। न्यासः इति पदं भवन्तः श्रुतवन्तः स्युः। न्यासम् इत्युक्ते स्थापनं। यत्र यं स्थापनीयं तत्र तं स्थापनम् इत्युक्ते सन्न्यासः। सम्यक् मनोबुद्धयः यत्र स्थापनीयं तत्र स्थापितम् इति भावः सन्न्यासः। अङ्गन्यासः इत्युक्ते अङ्गेषु देवता तेजं स्थापनं, तदेव अङ्गन्यासः। करन्यासः इत्युक्ते करे अस्माकं फिङ्गर्स् मध्ये एनर्जी सेण्टर्स् भवन्ति, अतः एव सर्वपूजेषु करन्यासं कुर्मः। करन्यासमये अङ्गुष्ठाभ्यां नमः इति, एवम् अङ्गुष्ठाभ्यां नमः इति। अङ्गुष्ठ अग्रं
स्पर्शयामः एकवारम् अंगुष्ठाभ्यां नमः तत्सतु ब्रह्मात्मने अंगुष्ठाभ्यां नमः वरेण्यं विष्णुआत्मने तर्जनीभ्यां नमः तर्जनीं स्पृशामः अनन्तरं विष्णुआत्मने मध्यमाभ्यां नमः अनामिकाभ्यां नमः कनिष्ठिकाभ्यां नमः करतलकरपृष्ठाभ्यां नमः इति सर्वदा भवति। अतः एव नामानि उपयुक्तानि भवन्ति। अंगुष्ठः तर्जनी मध्यमा अनामिका कनिष्ठिका इति। अस्तु। अनन्तरं पूर्वतन गानस्य अनन्तरमस्ति अस्माकं विषयः अस्ति सम्भाषणम्। एकवारं पूर्वतनकक्षायां वयम् एतत् श्रुतवन्तः गृहिणयोः सम्भाषणं विशिष्ट अतिथिः आगच्छति अतः शारदा मालतीयोर्मध्ये सम्भाषणं श्रुतवन्तः। इदानीं वयम् इतोपि एकं सम्भाषणं स्वीकृत्य कुर्मः। गृहिण्योः सम्भाषणम् इति अस्ति, पश्यामः। पठितुं शक्यते वा? भगिनी भवती शीला, महोदय भवान् गीता भवतु। आसीत् आसीत् आसन् आसम् आस्म एकवचने सः आसीत् अहम् आसन् इति। प्रथमपुरुषे किं भवति? आसीत्। रामः नाम राजा आसीत् इति। दशरथो नाम राजा आसीत्। आसन् इति बहुवचने बहुवचने। तथैव अहम् आसं वयम् आस्म। अवगतम्? उत्तमपुरुषे किं भवति? आसम् अहम् आसं वयम् आस्म। अस्तु, उत्तमपुरुष। उत्तमपुरुष। आसीत् आसन् इति प्रथमपुरुषे एकवचनं बहुवचनं। तथैव भूतकाले भूतकालरूपाणि। इदानीं सम्भाषणं पश्यतु। शीला। हरि ओम्। गीते अस्ति किं गृहे? ओहो शीले, किं भोः दर्शनमेव दुर्लभम्। कुत्र गतवती आसीत्? कुत्रापि न गता अहं गृहे एव आसम्। 15 दिनेभ्यः बहूनि कार्याणि। भवती अपि न आगतवती खलु? What is she trying to tell? कुत्रापि नागता अहम्। I did not go anywhere. गृहे एव आसम्। अहं गृहे एव आसम्। 15 दिनेभ्यः लास्ट 15 days बहूनि कार्याणि, lot of work. भवती अपि न आगतवती खलु? भवती अपि न आगतवती। You also didn't come, right? अस्तु। अहं मम भगिनी परिवारः मम पुत्री च तिरुपतिं गतवन्तः आस्म। तत्र अस्माकं गृहस्य पूजा आसीत्। तत्र तु जनानां सम्मर्दः एव आसीत्। तत्सर्वं समाप्य ह्यः एव आगताः। ह्यः एव आगताः। I came. We went to Tirupati, which is her sister's place, and they had some puja where the lot of people came. No, along with her sister's family,
Sister's and family. she went to Tirupati. Oh, okay. Okay. मम गृहे पुरातनाति कानिचित् पुरातनानि कानिचन पुरातनानि कानिचित् भग्नानि नष्टानि च वस्तूनि आसन् तानि विक्रय अन्यते नूतनानि वस्तूनि आनीतवन्तः पुनः स्मः पठतु तानि विक्रीय पुनः पठतु तानि विक्रीय अन्यानि नूतनानि वस्तूनि आनीतवन्तः स्मः तदेव कार्यम् यथा अर्थबोध यथा पठामः तथा अस्माकमपि अर्थबोधः भवतु. Okay, so we just don't read, we understand and read. So वस्तूनि आनीतवन्तः स्मः तदेव कार्यं, तदा एव भावः अपि भवति. अस्तु गीता. महोदय प्रथमः वचनं किम् इत्युक्ते मम गृहे पुरातनानि ओके कानिचित् भग्नानि नष्टानि च वस्तूनि आसन्. तस्याः गृहे लाट् आफ् ओल्ड् भग्नानि torn and नष्टानि भग्नानि नष्टानि torn and gone bad वस्तूनि आसन्. old items are there. She has to get rid of them for some weight or something and नूतन वस्तूनि आनीतवन्तः. तदेव. ओके गीता. तद्दिने गमनसमये आपणगमनसमये मार्गे भवत्याः पुत्रः मृतवान् आसीत्. सः उक्तवान् यत् मम जनन्याः गृहे बहूनि कार्याणि इति. What is taddinani? Taddine, on that day. On that day. Oh, okay. On that day. On that day, Apanagamana Samaye, Marge, while going to the store, I saw your son and he told you are super busy. Mahoday, the taddine word, is that correct? It shouldn't it be tad and the ikara should be on the second da, right? Correct. Yeah, there is a small typo there. Yeah. Okay. स्वीकरोतु प्रसादं सुशीला अपि नास्ति नगरे इति मन्ये. सा तु नगरे एव अस्ति. ह्यः मम गृहम् आगता आसीत्. एवम् आगच्छतु सा. एवम् अलगा आगच्छतु सा सम्यक् तर्जयिष्यामि आगच्छतु सा सम्यक् तर्जयिष्यामि ताम्. అలాగా తను రాని దాన్ని శుభ్రంగా తిడతాను. తర్జయిష్యామి. अहम् आगच्छामि. अद्य मम गृहं प्रति मम माता आगच्छति. सा 6 दिनानि अत्रैव वासं करिष्यति. अतः सप्ताहं यावत् नागच्छामि. तिष्ठतु भोः सर्वदा भवत्याः त्वरा किञ्चित् तिष्ठतु. नैव भवती अन्यथा मा चिन्तयतु. आगच्छामि पुनः. अस्तु तर्हि पुनर्मिलावः. अवगतं सम्भाषणम् अवगतम्. अस्तु తెలుగులో చెప్పండి. దేనికైనా
అహం ఆగచ్చామి, నేను వెళ్ళొస్తాను. అద్య వెళ్ళొస్తాను. అద్య మమ గృహం ప్రతి మాత ఆగచ్చతి, మా అమ్మగారు వస్తారు ఈరోజు. సా షడ్దినాని అత్రే వాసం కరోత, ఆవిడ 6 రోజులు ఉంటారు. అతః సప్తాహం యావత్ నాగచ్చామి, అందుకోసం ఈ వారం నేను వాళ్ళ ఇంటికి వెళ్ళను. తిష్టతు భోః, ఉండండి ఉండండి. సర్వదా భవత్యాః తర, మీకు ఎప్పుడు తొందరే. కించిత్ తిష్టతు, ఇంకొంచెంసేపు ఉండండి. నైవ భవతే అన్యథా మీరేం అనుకోవద్దండి. ఆగచ్చామి పునః, మళ్ళీ వస్తానండి. అస్తు తర్హి పునర్మిల, మళ్ళీ కలుద్దామండి. దట్స్ ఇట్. అస్తు అస్తు, సంభాషణం అభవత్. अंशः आसीत् इस् प्रथम पुरुषे, आसन् बहुवचने, आसम् एकवचने, उत्तम पुरुषे आस्म बहुवचने. अस्तु, पुनः इदानीं सम्भाषणम् अभवत्, गीतम् अभवत्, ततः पुनः एतत् प्रति गच्छामः. पुनरावर्तनम् एकवारं. षष्ठी बहुवचनरूपं, भवान् पुल्लिङ्गं पदानि सर्वाणि पठन्तु महोदय. सुरेशः एकनिमिषं, एकवचनं न आवश्यकम्, एतत् पठतु. सुरेशः सुरेशस्य, सुरेशाः सुरेशाणाम्, एकवचनं बहुवचनं द्वयोरपि अस्ति, अतः. सुरेशः सुरेशस्य, सुरेशाः सुरेशाणां, गजः गजस्य, गजाः गजानां, हरिः हरेः हरयः हरीणां, कविः कवेः कवयः कवीनां, शम्भुः शम्भोः शम्भवः शम्भूनां, भानुः भानोः भानवः भानूनाम्, अंबुजा अंबुजायाः अंबुजाः अंबुजानां. षष्ठी विभक्ति. षष्ठी एकवचनं बहुवचनं तदेव. गिरिजा गिरिजायाः, मीनाक्षी. न यत्र नास्ति तदपि वदतु. गिरिजा गिरिजायाः, గిరిజాః గిరిజానాం. ఓ గిరిజాః గిరిజానాం అంటే గిరిజ వాళ్ళ యొక్క, గిరిజ యొక్క గిరిజాః బాలికా इति स्वीकरोतु. बालिकाः बालिकाः बहुवचनं, बालिकानाम् इति षष्ठी बालिकलेख. मीनाक्षी मीनाक्ष्याः, इकारान्त शब्दः. मीनाक्ष्यः मीनाक्षीणां, धरणी धरण्याः, धरण्यः धरणीनां, युवतिः युवत्याः, युवत्यः युवतीनां. युवतीनां भवति, अणाम् इति न भवति. न भवति, रेफः नास्ति इति कारणात्. सो युवत्यः युवतीनाम्. अनन्तरं महोदय नपुंसकलिङ्गरूपं. पुस्तकं पुस्तकस्य, पुस्तकाः पुस्तकं बहुवचनं किं भवति रूपं? पुस्तकानि पुस्तकानां, पत्रं पत्रस्य, पत्राणि पत्राणां, गृहं गृहस्य, गृहाणि गृहाणां, धनं धनस्य, धनानि धनानाम्. सर्वनाम शब्दाः. सः तस्य, ते तेषां, एषः एतस्य, एते एतेषां, कः कस्य, के केषाम्, अयम् अस्य, इमे येषां, यः यस्य, ये येषां, भवान्
भवतः, भवन्तः, भवताम्, अहं, मम, वयं. The last one is अस्माकम् अस्माकम्. Okay. स्त्रीलिङ्गं सा तस्याः ताः तासां एषा एतस्याः एताः एतासां का कस्याः काः कासाम् इयम् अस्याः इमाः आसां या यस्याः याः यासां भवती भवत्याः भवत्यः भवतीनाम्. Little tricky. Tat, tasya, te, तेषाम्, एतत्, एतस्य, एते, एतेषां, किं, कस्य, के, केषाम्, इदम्, अस्य, इमे, एषाम्, यत्, यस्य, ये, येषाम्. एतत् पुनरावर्तनमेव पूर्वतनकक्षायाः. इदानीं किं कुर्मः इत्युक्ते सामान्यक्रियापदानि अपि एकवारं पठन्तु, पट्टिकां पठन्तु. बहुवचनरूपं गच्छति. भवान् महोदय भवान् पठतु. गच्छति, गच्छन्ति, पठति, पठन्ति, लिखति, लिखन्ति, पश्यति, पश्यन्ति. उत्तमपुरुषे किं भवति? गच्छामि, गच्छामः, पठामि, पठामः, लिखामि, लिखामः, पश्यामि, पश्यामः. अन्य क्रियापदानि विशिष्ट क्रियापदानि पठन्तु. करोति, कुर्वन्ति, शृणोति, शृण्वन्ति, शक्नोति, शक्नुवन्ति, जानाति, जानन्ति, क्रीणाति, क्रीणन्ति, गृह्णाति, गृह्णन्ति, ददाति, ददति, यच्छति, यच्छन्ति, रोदति, रुदन्ति. तत्र गृह्णाति इति क्लेशः भवति वक्तुं. यत्र हकारः अस्ति चेत् आदौ संयुक्ताक्षरम् उक्त्वा अनन्तरं हकारं वदतु. यथा गृह्णाति इति वदतु. आदौ नकारः वक्तव्यम्, अनन्तरं हकारः. तदा सुलभं भवति. भगिनी, उत्तमपुरुषे. उत्तमपुरुषे एकवचनं बहुवचनं. करोमि, कुर्मः, शृणोमि, शृण्मः, शृणुमः, शक्नोमि, शक्नुमः, जानामि, जानीमः, क्रीणामि, क्रीणीमः, गृह्णामि, गृह्णीमः. तथैव गृह्णामि, गृह्णीमः, गृह्णामि, गृह्णीम, ददामि, दद्मः, दद्मः, यच्छामि, यच्छामः, रोदिमि, रुदिमः. रोदिमि, रुदिमः इति विशेष. आज्ञासमये उकारः आगच्छति. यथा पठतु, एकवचने पठन्तु. आज्ञा वा प्रार्थना. भवान् पठतु इति वदामः. पठतु, पठन्तु, लिखतु, लिखन्तु, गच्छतु, गच्छन्तु, तिष्ठतु, तिष्ठन्तु, ददातु, ददतु. ददातु, ददतु. करोतु, कुर्वन्तु, शृणोतु, शृण्वन्तु, जानातु, जानन्तु, क्रीणातु, क्रीणन्तु, गृह्णातु,
गृह्णातु गृह्णन्तु गृह्णातु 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 गृह्णन्तु गृह्णन्तु। केचन विशिष्टधातवः कृ इति धातुः करोति, गम गच्छति, पा पा पिबति, पिबति, श्रु शृणोति, गृह ग्रह ग्रह गृह्णाति, गृह्णाति, ज्ञा ज्ञा जानाति, जानाति, नी नीति नयति नयति, नयति, ष्ठा ष्ठा तिष्ठति, तिष्ठति, रुद् रुद् रोदति, शक्लृ शक्नोति, शक्नोति, अस् अस्ति, अस्ति, दृश् पश्यति, पश्यति, क्रीञ्ज क्रीणाति, प्रच्छ पृच्छति, घ्रा जिघ्रति, वा वाति, धा दधाति, ह्वे वयति। महोदय रुद् रोदिति और रुदिति रोदिति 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 रुदिमि भवति से रुद् रोदिति he is crying, rudanti all the kids are crying, rodimi I was crying, rudimah we were crying, we are crying. अवगतम्? वा इत्युक्ते महोदय वाति वा वाति वायुः to breeze. breeze. Dha to carry, dha dharati dadhati, dha is to carry. जिघ्राति इत्युक्ते Smell. Okay, जिघ्रा, gra is to smell. Okay, vati to flow like a breeze. And poyati poyati way, the last one, way poyati, hve vayati pashamah is to to call, I think. Let's check. ahvayati. Okay, ahvanam. Where it? Range to challenge, to call, to invoke. Okay, to challenge, to invoke. That is the meaning. Invoke. Okay. So we covered this, and the last one also we did. Now that we did that, let's get back to because remember last week, before that we did this. Okay, we did this part, right? Yes. So we need to do this. Bahuvachanam prathama vibhakta. Bhavan Arunaha bhavatu, bhavati Maheshah bhavatu. Okay. Namaste Mahesha. Swagatam. Agachatu. Upavishatu. संस्कृतपाठः प्रचलति किम्? एते किं कुर्वन्ति? इदानीं गृहकार्यं प्रचलति। एते बालकाः सम्भाषणं लिखन्ति। ते बालकाः चर्चां कुर्वन्ति। एताः बालकाः कथां लिखन्ति।
ताः बालकाः प्रश्नवाक्यानि लिखन्ति। प्रश्नवाक्यानि लिखन्ति। एते भवतः सहायकाः किम्? आम्, वयं बालकानां सहायं कुर्मः। साहाय्यं कुर्मः। बालकाः पठन्ति, भवन्तः तेषां साहाय्यं कुर्वन्ति। एषः पाठनक्रमः उत्तमः अस्ति। बालकान् उद्दिश्य, भोः बालकाः, सम्भाषणलेखनं समाप्तं किम्? तर्हि भवन्तः चर्चां कुर्वन्तु। भोः बालकाः, कथालेखनं समाप्तं किम्? भोः बालिकाः। ओ, भोः बालिकाः, कथालेखनं समाप्तं किम्? तर्हि भवत्यः प्रश्नवाक्यानि लिखन्तु। मित्र, अहम् आगच्छामि तावत्। भोः बालकाः, भवन्तः सम्यक् पठन्तु। अस्तु, वयं सम्यक् पठामः। एतद् पट्टिका न आवश्यकं, किमित्युक्ते वयं कृतवन्तः। तदेव पट्टिकाम् इतोपि विस्तृतरूपेण कृतवन्तः। क्रियापदानां बहुवचनरूपमपि दृष्टवन्तः। ओके, सेकेंड वन आई एम स्किपिंग एंड दिस आल्सो वी सा। अत्र पश्यन्तु दिस बुलेट पॉइंट। त्वम् इत्यस्य मूलरूपं युष्मद् इति। ओके, युष्मद् शब्दः एतस्य प्रयोगे यत्र भवति तत्र मध्यमपुरुषरूपः इत्युक्ते पठसि, लिखसि इति इत्यादीनि प्रयोक्तव्यानि। सरलतया दृष्ट्या वयम् एतस्मिन् अर्थे भवत् शब्दस्य भवान्, भवति इति प्रयोगं कुर्मः, तदा प्रथमपुरुषक्रियापदस्य एव प्रयोगः भवति। ओके, भवतः नाम किम् इति वदामः। भवान् किं पठति, भवान् गच्छति। ओके, प्रथमपुरुषरूपं। किन्तु त्वं पठसि भवति। इफ् यू आर् टु, अर्थः समानमेव, किन्तु भवान् इति, भवान् भवति इति उपयोजनेन किं भवति, सरलतया सरलं भवति। अतः एव एकमेव मध्यमपुरुषरूपं न आवश्यकम् इति मत्वा संस्कृतभारत्या सर्वदा भवान्, भवति इति एव उपयोगं कुर्वन्ति। अवगतम्? So if you were to use tvam, we have to remember the appropriate kriya pada form also, si iti. तत् किञ्चित् क्लेशाय। अस्तु, अहम् इत्यस्य मूलरूपम् अस्मत् शब्दः। एतस्य प्रयोगः यत्र भवति तत्र उत्तमपुरुषक्रियापद रूपाणि प्रयोक्तव्यानि। अहं गच्छामि, अहं गच्छति इति न वक्तव्यम्। अहं पठामि, अहं लिखामि, अहं खादामि। अस्मत् शब्दं युष्मत् शब्दं च विहाय इतरत्र सर्वत्र प्रथमपुरुषप्रयोगः करणीयः। यथा बालकः, बालिका, नपुंसकं, तत् वयं जानीमः। गच्छति, गच्छतः, सर्वदा तीति तीति इति एव आगच्छति। एतदपि दृष्टवन्तः। सम्बोधनं, बहुवचने सम्बोधने भोः बालकाः पठन्तु इत्युक्ते सम्बोधनप्रथमाविभक्त्याम् अपि च प्रथमाविभक्त्यां क्रियापदस्य रूपं समानमेव भवति। बालकाः पठन्तु, भोः बालकाः पठन्तु, समानमेव। पठति, पठतु इत्यादीनां पठ धातोः रूपाणि क्रियापदस्य मूलरूपं धातुः इति कस्मिन् पदस्य मूलरूपं किम् इति, क्रियापदस्य मूलरूपं किम् इति एतदपि दृष्टवन्तः वयम्। ओके, ऐ एम् स्किप, वी रेड दिस वन, सो मूव टू द नेक्स्ट वन। अभ्यासं कुर्मः। नागेशः वसुदेवस्य मित्रं, सः वासुदेवस्य गृहं गन्तुम् इच्छति। अतः वासुदेवः नागेशं प्रति एकं सन्देशं प्रेषितवान् अस्ति। तत्र मार्गविवरणम् अस्ति। सो महोदय, भवान् पठतु। डायरेक्शन्स्।
Okay. Hmm. Okay. भवान् स्वगृहतः मल्लेश्वरवृत्तम् आगच्छतु. वृत्तम् इत्युक्ते come to the Malleshwaram circle. Malleshwaram circle. Yeah. So do we have to change it to the Uttama Purushah? Na kimapi na avashyakam. He is going to give the instructions. First read the context. Tatra एकचत्वारिंशत् 41. एकचत्वारं यानम् आरोहतु. Take 41 bus. Take 41 bus. अन्तिमस्थानकं गान्धी वीथिकाम् आगच्छतु. Okay. मध्ये कुत्रापि न अवतरतु. Don't get down the middle. यानात् अवतीर्य पार्श्वस्थस्य पद्मसदनस्य पुरतः तिष्ठतु. पद्मसदन. ओके. पद्मसदनस्य पुरतः तिष्ठतु. ओके. मम भगिनी पठतु. मम अनुजः यानेन तत्र आगच्छति. तेन सह मम गृहं प्राप्नोतु. षड्वादनपर्यन्तं प्रतीक्षां करोतु. षड्वादनानन्तरम् अपि मम अनुजः न आगतः चेत् भवान् त्रिचक्रिकया आगच्छतु. ऑटो. Okay. अथवा अनुजः न आगतः चेत् मह्यं दूरवाणीं करोतु. अद्य रात्रौ मम गृहे एव तिष्ठतु. श्वः प्रातः इतः एव विद्यालयं गच्छतु. इतः so श्वः प्रातः in the morning itah eva. So from here itself you go to the college from here itself. Okay. एतं सन्देशं दृष्ट्वा अहम् एवं करोमि इति नागेशः चिन्तितवान्. उदाहरणानुसारं तत् चिन्तनं लिखत. अहं स्वगृहतः मल्लेश्वरं गच्छामि. पुरुष सर्वे वाक्यानि आज्ञा प्रथम पुरुष आज्ञा रूपेण आज्ञा वा संदेश रूपेण प्रार्थना. इदानीं उत्तम पुरुषे कथम् इति अहं स्वगृहतः मल्लेश्वरं गच्छामि. तत्र एकचत्वारयानम् आरोहयामि. अस्तु. अनन्तरं अन्तिमस्थानकं गान्धीवीथिकां प्राप्नोमि. आगच्छामि. मध्ये कुत्रापि न अवतरामि. यानात् अवतीर्य पार्श्वस्थस्य पद्मसदनस्य पुरतः तिष्ठामि. तस्य अनुजः यानेन तत्र आगच्छति. तेन सह त्वं गृहं तेन सह अहं तस्य गृहं प्राप्नोमि. ओके. अहं तस्य गृहं प्राप्नोमि. तेन सह अहं तस्य गृहं प्राप्नोमि.
प्राप्नोमि. Okay. षड्वादनपर्यन्तं प्रतीक्षां करोमि. करोमि. षड्वादनानन्तरम् अपि षड्वादनानन्तरं दीर्घमस्ति. षड्वादनानन्तरम् अपि तस्य अनुजः न आगतः चेत् अहं त्रिचक्रिया आगच्छामि. त्रिचक्रिकया गच्छामि. त्रिचक्रिकया आगच्छामि. गच्छामि भवति. गच्छामि भवति खलु. When he says आगच्छतु, when I say I would say गच्छामि. अथवा अनुजः न तस्य अनुजः न आगतः चेत् तस्मै दूरवाणीं करोमि. तस्मै दूरवाणीं करोमि. अद्य रात्रौ तस्य गृहे एव तिष्ठामि. श्वः प्रातः ततः एव विद्यालयं गच्छामि. अस्तु. बहुवचनरूपेण अधस्तनवाक्यानि परिवर्तयन्त. यथा उदाहरणं सः बालकः पठति, ते बालकाः पठन्ति. करोतु. एषः तरुणः लिखति, एते तरुणाः लिखन्ति. कः बालकः तिष्ठति, ते बालकाः तिष्ठन्ति. सा बालिका क्रीडति, ताः बालिकाः क्रीडन्ति. एषा युवतिः शृणोति, एते युवत्याः एताः युवतयः एताः युवत्यः शृण्वन्ति. का विद्यार्थिनी जानाति, काः विद्यार्थिन्यः जानन्ति. भवान् ददाति, भवन्तः ददति. भवती शक्नोति, भवत्यः शक्नुवन्ति. एषः बालकः रोदिति, एते बालकाः रुदन्ति. सा गृहिणी क्रीणाति. सा गृहिणी क्रीणाति. सा विल बी ताः. ओके. ताः गृहिण्यः क्रीडन्ति. का कर्मकारी करोति. ते काः कर्मकर्यः कुर्वन्ति. एषः छात्रः गृह्णाति. एते छात्राः गृह्णन्ति. छात्रः अहं जानामि. छात्राः वयं
जानीमः। जानीमः। ग्राहकः अहं क्रीणामि, ग्राहकाः वयं क्रीणीमः। क्रीणीमः। प्रयत्नशीलः अहं करोमि, प्रयत्नशीलाः वयं कुर्मः। उदारः अहं ददामि, उदाराः वयं उदाराः वयं दद्मः। अधो निर्दिष्टेषु रिक्तस्थानेषु बहुवचनरूपाणि लिखत। यथा एतस्य मार्गस्य चित्रं लिखतु, एतेषां एतस्य मृगस्य चित्रं लिखतु, एतेषां मृगाणां चित्रं लिखन्तु, तस्य वृक्षस्य शाखाः गृह्णन्तु। तस्य तेषां वृक्षाणां शाखां गृह्णन्तु। शाखां गृह्णन्तु। शाखायां न शाकानि शाखाः शाखायां शाखायाः शाखां गृह्णातु एव। शाखां गृह्णन्तु। ओके। एतस्य बालकस्य कदाः शृणोतु। क्षम्यतां, शाखाः एव। तेषां वृक्षाणां शाखाः गृह्णन्तु। एतस्य बालकस्य कदाः शृणोतु। एतेषां बालकानां कदाः शृण्वन्तु। तस्याः कर्मकार्याः वचनं शृणोतु। तेषां कर्मकारिण्यां तासां कर्मकारीणां वचनं शृण्वन्तु। वचनानि शृण्वन्तु। एतस्य पात्रस्य प्रक्षालनं करोतु। एतेषां पात्राणां प्रक्षालनं कुर्वन्तु। कस्य बालकस्य पुस्तकानि स्वीकरोमि। कस्याः बालकानां पुस्तकानि स्वीकुर्मः। एतस्याः कदायाः अर्थं जानातु। एतासां कदानाम् अर्थं जानन्तु। भवत्याः स्वभावम् अहं जानामि। भवतीनां स्वभावानां वयं जानीमः। कस्याः लतायाः पुष्पाणि अवचिनोमि। स्वीकरोमि। सेलेक्ट। अवचिनोमि। कस्याः will be कासां लतानां पुष्पाणि
अवचिन्मः अवचिन्मः ओके अवचिनोमि अवचिन्मः अवचिन्मः भवत्याः लेखन्याः आकारः सुन्दरः भवतीनां लेखन्याम् आकारः लेखनीनाम् आकारः सुन्दरः तस्याः सञ्चिकायाः क्रयणे मम इच्छा नास्ति तस्याः तासां सञ्चिकानां क्रयणे मम वयम् इच्छा नास्ति मम अस्माकं वयम् इस् वी मम अस्माकम् इस् अवर्स् अस्माकम् इच्छा नास्ति अधो निर्दिष्टानां क्रियापदरूपाणां धातुरूपं निर्दिशत चलति चल धातुः भवति भू इति धातुः भू इति धातुः ददातु दा इति धातुः कुर्मः खादति खाद क्रीणातु क्रीञ्ज इति धातुः जानीमः ज्ञा इति धातुः तिष्ठन्ति स्था इति धातुः like स्थापयति तिष्ठन्ति स्था that's why it's स्था शकार ठकारः खनति खन इत्युक्ते महोदय डिग् खनति वदामः वद क्षिपति क्षिप रोदति रुद् शक्नुवन्ति शक्ल हसति हस अटन्ति अट पतामि पत इति धातुः इदानीम् अभ्यासः अस्ति पिबतु स्थापयतु योजयतु ददातु चायं कथं करणीयम् इति चायपद्धतिः भवान् प्रथमं क्षीरं पिबतु उष्णीकरोतु क्षीरं ददातु उष्णीकरोति you heat the milk उष्णीकरोति ततः अर्धचषकमितं जलं चुल्लेः उपरि स्थापयतु जलं सम्यक् जलं सम्यक् क्वथयतु बायिल् इट् क्वथनम् इत्युक्ते बायिल् ओके जलं यथा क्वथति तदा चमसमितं चायचूर्णं जले योजयतु चमसमितां शर्करा जलेन स्थापयतु योजयतु स्थापयतु समानं निमेषद्वयस्य अनन्तरं चायकषायं शोधिन्या शोधयतु फिल्टर् शोधिते चायकषाये अर्धचषकमितं क्षीरं स्थापयतु योजयतु सिद्धं चायपानीयम् अतिथये ददातु भवानपि किञ्चित्
पेबात् अवग्. Hmm. Okay, so repeat next. we learned the chaya. अनन्तरम् एतद् अद्य न कुर्मः. ओके, अत्र तत्र इति अग्रिम. किन्तु अद्यतन अस्माकं सुभाषितानि सन्ति किल. भवन्तः दीर्घं सुभाषितं कृतवन्तः खलु. दिस् वन्, दिस् वी विल् रिमैण्ड ourselves once. यस्माच्च येन च यथा च यदा च यच्च यावच्च यत्र च शुभाशुभमात्मकर्म तस्माच्च तेन च तथा च तदा च तच्च तावच्च तत्र च विधातृवशादुपैति. Okay, this is a beautiful subhashitam from Mitralabham. Okay, Hitopadeshat. So this we covered last time. This is where we stopped. So next one onwards. This you remember the meaning? Telugulo చెప్పండి పర్వాలేదు. యస్మాత్ చ దేని వలనైతే, యస్మాత్ దేని కొరకు, ఏన దేని వలన, యథ ఎలాగైతే, యదా ఎక్కడ, యచ్చ ఎవరిచే, యావచ్చ ఎంత పరిమాణమైతే, యత్ర ఎక్కడైతే, శుభాశుభ ఆత్మకర్మ మనం చేసినటువంటి శుభాశుభ కర్మలు చేస్తాము, అదే మళ్ళీ అదే, తస్మాచ్చ దానివల్లనే, తేన దానివల్లనే, తథా అలాగే, తదా అప్పుడే, తచ్చ తావచ్చ వాడి వల్లనే, తావచ్చ అదే పరిమాణంలో, అక్కడే, విధాతృవశాద్ ఉపైతి దైవ ఘటనం వల్ల మళ్ళీ దాని యొక్క ఫలితాన్ని అదే విధంగా మనం పొందుతాము. అంటే ఈ కర్మ సిద్ధాంతం అంతా కూడా ఇక్కడ చెప్పబడింది. అస్తు. నమాతృ సదృశో బంధు మహోదయ. నమాతృ సదృశే సదృశో బంధు. నమాతృ సదృశ సఖా. నమాతృ సదృశ సఖా. కుపుత్రో భువి జాయేత. కుపుత్రో భువి జాయేత. నకుమాతా భవేత్ క్వచిత్. నకుమాతా భవేత్ క్వచిత్. నమాతృ సదృశో బంధు. తల్లిని మించిన స్నేహితుడు ఉండడు, బంధువు ఉండడు. నమాతృ సదృశ సఖా. తల్లిని మించిన మిత్రుడు ఉండడు. కుపుత్రో భుజాయత. చెడ్డ కొడుకు ఉండవచ్చును కానీ, నా కుమాత భవేత్ క్వచిత్. చెడ్డ తల్లి ఉండదు. అస్తు. ద్వితీయం. శరీరే జర్జరీభూతే వ్యాధిగ్రస్తే కలేవరే. శరీరే జర్జరీభూతే శరీరే జర్జరీభూతే వ్యాధిగ్రస్తే కలేవరే. వ్యాధిగ్రస్తే కలేవరే. ఔషధం జాహ్నవీతోయం. ఔషధం జాహ్నవీతోయం. వైద్యో నారాయణో హరిః. వైద్యో నారాయణో హరిః. అస్తు. యథా శరీరः వ్యాధిగ్రస్తः భవతి, తథా ఔషధం జాహ్నవీతోయవత్ భవతి, వైద్యः నారాయణవత్ భవతి ఇతి భావः. జాహ్నవి ఇత్యుక్తే గంగా. జాహ్నవి ఇత్యుక్తే గంగాతోయం. యథా గంగాతోయం పాప నివారణం కరోతి, తథా ఔషధం రోగ నివారణం కరోతి. యథా వైద్యः రోగం అపాకరోతి, నారాయణः హరిः పాపం అపాకరోతి. జర్జరీభూతే ఇత్యుక్తే శిథిలీభూతే,
जर्जरे इत्युक्ते शिथिलीभूते, डिटीरियरेटेड्। पुण्यस्य फलमिच्छन्ति, पुण्यस्य फलमिच्छन्ति, पुण्यं नेच्छन्ति मानवाः, पुण्यं नेच्छन्ति मानवाः, न पापफलमिच्छन्ति, न पापफलमिच्छन्ति, पापं कुर्वन्ति यत्नतः। पापं कुर्वन्ति यत्नतः। जनाः पुण्यस्य फलम् इच्छन्ति, पुण्यफलात् यत् फलितं भवति तद् इच्छन्ति, किन्तु पुण्यकार्यं कर्तुं न इच्छन्ति। तथा एव पापस्य फलं न इच्छन्ति, किन्तु पापकर्माणि प्रयत्नतः यत्नतः तदेव जानन्नपि तदेव कुर्वन्ति, पापम् आचरन्ति। पुण्यस्य फलमिच्छन्ति, पुण्यं नेच्छन्ति मानवाः, न पापफलमिच्छन्ति, पापं कुर्वन्ति यत्नतः। अवगतम्? अवगतम्। अंगं गलितं पलितं मुंडम्, अंगं गलितं पलितं मुंडम्, दशनविहीनं जातं तुण्डम्, दशनविहीनं जातं तुण्डम्, वृद्धो याति गृहीत्वा दण्डम्, वृद्धो याति गृहीत्वा दण्डम्, तदपि न मुञ्चति आशापिण्डम्। तदपि न मुञ्चति आशापिण्डम्। अंगं गलितं, शरीर अंगानि गलितानि शिथिलानि, पलितं मुंडं, मुंडं हास्यं पलितं, न पलितं, पलितम् इत्युक्ते हे పండిపోయిందన్నమాట, తల పండిపోయింది, జుట్టు పండిపోయింది. ఓకే, ఫలితం ముండం. దశన విహీనం జాతం తుండం, దశన విహీనం, ఆల్ ద టీత్ ఆర్ గాన్. ఓకే, తుండం, తుండం ఇస్ మౌత్, ఆల్ ద టీత్ ఆర్ గాన్. किन्तु वृद्धः अभवत्, इदानीं वृद्धः अभवत्। वृद्धस्य अवस्था कथमासीत्? अङ्गं गलितं, पलितं तुण्डं, पलितं मुण्डं, दशनविहीनं जातं तुण्डं। वृद्धः गृहीत्वा दण्डं गृहीत्वा गच्छति, किन्तु तदपि आशापिण्डं न मुञ्चति, तस्य आशा न गच्छति, अपगच्छति इति. అప్పుడు కూడా తాత పెళ్లి చేసుకుంటావా అంటే నాకు పెళ్లిని ఎవరిస్తారు అంటాడు. సో అంగం గలితం పలితం ముండం, దశన విహీనం జాతం తుండం, వృద్ధో యాతి గృహీత్వా దండం, తదపి న ముంచతి ఆశాపిండం. అస్తు. దినయామిన్యౌ సాయం ప్రాతః, दिनयामिन्यौ सायं प्रातः, శిశిర వసంతౌ పునరాయాతః, शिशिरवसन्तौ पुनरायातः, కాలః క్రీడతి గచ్చత్యాయుః, कालः क्रीडति गच्छत्यायुः, తదపి న ముంచతి ఆశావాయుః, तदपि मुञ्चति आशावायुः, तदपि न इति आवश्यकं, तदपि न मुञ्चत्याशावायुः, तदपि न मिस्सिङ्ग्, तदपि न मुञ्चति आशावायुः. मुञ्चत्याशावायुः. दिवससमयः, यामिनी रात्रिसमयः, सायं समयः, प्रातः समयः, शिशिरसमयः, वसन्तसमयः पुनः पुनः आगच्छन्ति एव. कालः सर्वदा क्रीडति, आयुः सर्वदा गच्छति, किन्तु आशा कदापि न अपगच्छति इति भावः. दिनयामिन्यौ सायं प्रातः, शिशिरवसन्तौ पुनरायातः, कालः क्रीडति गच्छत्यायुः, तदपि न मुञ्चत्याशावायुः. आशा इति न अपगच्छति. इदानीं भगिनी, नाभिषेको न संस्कारः, नाभिषेको न संस्कारः, सिंहस्य क्रियते वने, सिंहस्य क्रियते वने, विक्रमार्जितसत्त्वस्य, विक्रमार्जितसत्त्वस्य,
स्वयमेव मृगेन्द्रता अयमेव मृगेन्द्रता नाभिषेको न संस्कारः सिंहस्य क्रियते वने विक्रमार्जित सत्त्वस्य स्वयमेव मृगेन्द्रता सिंहस्य वने अटव्यां कोऽपि एषः राजा भवति इति अभिषेकं न कुर्वन्ति, राज्याभिषेकं न कुर्वन्ति, किरीटं न स्थापयन्ति, तादृश संस्काराः न भवन्ति वने। किन्तु स्वस्य बलेन विक्रमेण स्वस्य पराक्रमेण विक्रम आर्जितसत्त्वस्य स्वयमेव सिंहस्य स्वयं मृगेन्द्रतां प्राप्नोति। कोऽपि तस्य एषः राजा एषः एवम् इति तादृश न प्रकटनं न कुर्वन्ति, किन्तु स्वस्य विक्रमेण आर्जितसत्त्वस्य स्वयमेव मृगेन्द्रता. Okay, so by himself he declares that he is the king. Nobody need to declare somebody. तथा अस्माकमपि यदि विक्रमार्जितसत्त्वः अस्ति चेत् कोऽपि टैटल्स् न आवश्यकम् इति भावः। अवगतम्? अनन्तरम् एकोऽहमसहायोऽहम् कृशोऽहमपरिच्छदः स्वप्नेत्येवं विधा चिन्ता सप्नेऽप्येवं विधा चिन्ता मृगेन्द्रस्य न जायते। सिंहः कदापि सेल्फ पिटी मा करोति, न करोति। अहम् एका एव अस्मि, असहायः अस्मि, कृशः अस्मि, अपरिच्छदः अस्मि, मम उपरि कोऽपि नास्ति, एवं विधा चिन्ता स्वप्नेपि, even in his dreams, स्वप्नेपि एवं विधा चिन्ता मृगेन्द्रस्य न जायते। अतः एव सः मृगे इन्द्रः, अतः एव सः मृगराजा भवति। तादृश चिन्ता एव न भवति, तस्य डिक्शनरी मध्ये तादृश पदानि न भवन्ति। एकोऽहम्, असहायोऽहं, कृशोऽहम्, अपरिच्छदः इति पदानि तस्य कोशे एव न भवन्ति। अतः स्वप्नेपि, इवन इन हिज ड्रीम्स, एवं विधा चिंता मृगेन्द्रस्य न जायते। अवगतम्? अतः अस्माकमपि न करणीया इति सुभाषितकारस्य अभिप्रायः। सेल्फ पिटी कदा मास्तु इति। अहं एतत् न कर्तुं न शक्नोमि, एवम् अस्मि, एवं अहं असहायः अस्मि, कृशः अस्मि, रुग्मः अस्ति, एतादृशचिन्ता न आवश्यकं, कदापि न आवश्यकम्। अनन्तरम् अविश्रामं वहेद्भारम् वहेद्भारम् शीतोष्ण च न विन्दते ससन्तोषस्तथा नित्यम् त्रीणि शिक्षेत् गर्दभात्। अविश्रामं वहेत् भारम्। अविश्रामं, विश्रान्ति एव न भवति। अहं संसारभारं वहामि इति तादृशभावः एव मास्तु।
अविश्रामं विश्रान्ति एव न भवति 24/7 भवति शीतोष्ण च न विन्दते शीतः उष्णः तादृशभावः अपि न भवति स सन्तोषे तथादित्यं सन्तोषेण वहति अतः एतत् त्रीणि विषयानि गर्दभात् शिक्षेत् इत्युक्ते स्वीकृतव्या. So we need to learn these three characters. What are they? Avishramam. There is no pause 24/7. Bharavahanam. So carry the load. Okay. Sitoshne cha na vindate. Don't get carried away by ups and downs. Stay with, do these three things very cheerfully. That we learn from donkeys. Ajavad bhojanam kuryat. Adavat bhojanam kuryat. Ajavat. Ajavat bhojanam kuryat. Gajavat snanamacharet. Gajavat snanamacharet. Shukavat bhashanam kuryat. Shukavat bhashanam kuryat. Bhagavad dhyanamacharet. Bhagavad dhyanamacharet. Ajavat bhojanam kuryat. Gajavat snanamacharet. Shukavat bhashanam kuryat. Bhagavat dhyanamacharet. Ajaha ityukte Goat. goat. Eat like a Ajavat goat. eat like a goat. Kim karoti? Punah punah charvita charvanam karoti. Goat. Kinchidev khadati. Gajavat snanam acharet. Snanam That's like an elephant. Elephant. Dirghakalam yavat karoti. Gajaha snanapriya. Shukavat bhashanam kuryat. Madhuram bhashanam karoti. Shukaha. Bakaha. No, Shukaha ityukte parrot. Shuka. Bhagavat dhyanam acharet. Like a crane, just it stays, and if it makes a move, it gets it. But until then, at the right time, it will stand still and doesn't move. So these are the things to learn from these animals. I think this is our last, and we are at 9:15. Taha samapayamaha. Om sarve bhavantu sukhinah. Sarve santu niramayaः. Sarve bhadrani pashyantu. Ma kaschit dukkha bhavet. Om shanti shanti shanti. Dhanyavadah. I'll stop it. Dhanyavadah. ధన్యవాదాలు.